स्तुष्टुवागमसस्तनोभिः अशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः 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 हरिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलुजं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अतन्मच्मे सत्यं मच्मे अवत्तं माम् अवक्तारो अवस्त्रोतारो अवधातारो अवधातारो अवानोचानमवशिष्यम् अवपुरस्ताद अवदक्षिणात्ताद अवपश्चात्ताद अवोत्तरात्ताद अवचोर्वात्ताद अवाधरात्ताद सर्वतो मां वायुवागिसमन्तात् तं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयमेष्यति सर्वं जगदिदं त्वयत्प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमितापधाने त्वं गुणत्रयाभेदः त्वं देहत्रयाभेदः त्वं कालत्रयाभेदः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः स्वां